बन्धून्नो भगिनीनो मित्रांनो मी रविन्द्रचौधरी सर्वांना अभिवादन हरिः ॐ स्वस्तिश्रीगणेशाय नमः श्री श्रीसरस्वत्यै नमः ओम श्री परमात्मने नमः अथ प्रथमोऽध्यायः ओम प्रथमचरित्रस्य ब्रह्मा महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिकाबीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपं श्रीमहाकालीप्रीत्यर्थे प्रथमचरित्रे जपे विनियोगः अथ ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिखाश्चूलम् उषुण्डिं शिरः शङ्खं सन्दधन्तीं करैः श्रीनयनाम् सर्वाङ्गभूषावृतां पाददशकाम् देवे महाकालिकां यामसौ स्वपिते हरौ कमलजो हन्तुं मधुकैटभम् अथ श्रीदुर्गासप्तशती ॐ नमः शण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावरणिः सूर्यतनयो यो मनुकथ्यतेष्टमः निशामय तदुक्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूवमहाभागः सावरणिस्तनयो रवेः पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजा ऊत्समस्ते क्षितिमण्डले तस्य पालयत् सम्यक् प्रजाः पुत्राणि वौरसान् बभूशत्रवो भूपा सिनस्तदा विध्वंसिनस्तदा तस्य तैर्भवत् युद्धमतिप्रबलदण्डीनः न्यूनैरपि सतैर्युद्धैः कोलाविद्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिको भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलीर्भिर्दुष्टै दुर्बलस्य दुरात्मवीः कोशो बलम् चापहृतम् तत्रापि स्वपुरे तत् ततो मृगया व्याजेन हृत्स्वाम्य स भूपतिः एकाकि हयमारुह्य जगानगहनम् वनम् स तत्राश्रममद्राक्षिदद्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कौंसितकालम् च मुनिनाम् तेन सत्कृतः इतश्चेतश्च विचरन्तस्मिन् मुनिराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरं हि तत् मद्वृत्तैर्स्तैर्सद्वृत्तैर्धर्मतः स्थ पाल्यतेन वा न जाने मे शूरः अस्ति स दा मदः मम वैरिवशं यात् कानुभोवानुपिलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्त्यम् ध्रुवं तेध्य कुर्वन्त्यन्यम् महीभृताम् असम्यग्वयशीलस्तैः कुर्वद्भिः स्वततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्शसः स पृष्टस्ते न कस्त्वम् भूहितुश्चागमनेथ कः स शोक इव कस्मात्त्वम् दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सुतम् वैश्यः प्रस्रया वनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योहमुत्पन्नो धनिनाम् कुले निरस्तस्य, धनलोभाद साधुवे विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तशाक्तबन्धुवि सोऽहं न वेद्मि पुत्राणाम् कुशलाकुशलात्मिकाम् प्रवृत्तिम् स्वजनानाञ्च दाराणाम् छात्रसंस्थितः किम् तेषाम् गृहे क्षेमं मक्षेमं किं साम्प्रतं कथं ते किं न सद्वृत्ता दुर्वृत्ता किं नु मे सुताः राजोवाच यैर्निरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यै सन्त्यज्य पितृस्नेहं धनुर्बृदैर्निराकृता पतिस्वजनहार्दं च हार्दीतेष्वेव हार मे मनः विजानामि जातन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डे उवाच ततस्तौ सहितो विप्रं तं मुनिं समुपस्थितौ नाम स च पार्थिव सत्तं कृत्वा तु तौ यथा न्यायं यथाहं तेन संविदम् उपविष्टौ कथा काशीश्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवन्स्त्वमहं प्रष्टुमिच्छामेकं वतस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्तथा विना मम त्वगतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे च निकृतः पुत्रैदारैर्भूत्यैर्सथोज्जितः स्वजनेन च हार्दी हार्दि तथा एव तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दुष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ एतन्महाभाग। यन्मोः ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदुष्टयः ज्ञानिजो मनिजो सत्यं तु ते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादया ज्ञानं च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयो ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावुचञ्चुषो कणमोक्षाद्भुतान् मोहान् ईड्यमानानपिक्षुधा मानुषा मनुष्यव्याघ्र साभिराशाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहवर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरे हरेशैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्यमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेत्तजराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूतासनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यान् भवान् ब्रवीति कथमत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावाश्च सा देवी यत्स्वरूपा यदुद्भवा यत तत्सर्वं श्रोतुमिच्छामि त्वत्तु ब्रह्मविदां वर ऋषिर्वाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानाम् कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्राम् यदा विष्णुर्जगत्ते कार्णवीकृते कल्पान्ते भगवान् प्रभु तदा दवावसूरौ घोरौ विख्यातौ मधुपैटुभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ स नाभिकमले विष्णो सितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयवनिद्रां स्थितः विबोधनार्थाय हरेर्हरिनेत्रकृथालयाम् विश्वेश्वरीं जगद्धात्रीम् स्थितिसंहारकारिणीम् निद्राम् भगवतीं विष्णोर्तूलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता त्वमेव सन्ध्या सावित्री त्वम् देवी जननी परा त्वयेद्धार्यते विश्वम् त्वयेत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वम् च सर्वस्य गुणत्रयविभाविनी कालरात्रि महारात्रिर्मोहरात्रिश्च दारुणा त्वम् श्रीत्वमीश्वरीस्त्वम् श्रीस्त्वम् बुद्धिर्बोधलक्ष्णा लज्जा पुष्टिस्तथा तुष्टिस्त्वम् शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषिण्डी परिघायुधा सौम्या, सौम्या तराशेष, सौमेभ्यस्त अतिसुन्दरी परा पराणाम् परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सत्सद्वा अखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वम् किं स्तूयसे तदा यया त्वया जगस्त्रष्टा जगत्पात्यो जगत् सोऽपि निद्रावशम् नितः कस्त्वाम् स्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमिशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्वं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयैतौ दुरादर्शावसुरौ मधुपैटभौ प्रबोधं च जगत्स्वामी नियतामुच्यतोलभौ बोधश्चक्रेतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं सुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहू हृदयेभ्यस्ततोरसः तस्तौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च उत्त जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहि शयना तत्तस ददृशे च तौ वीर्य दुरात्मनावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावर्तुम् ब्रह्माणं जनतोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्मत्तौ मिति केशवम् श्रीभगवानुवाच भवेतामद्यमे तुष्टौ मम वद्यावुभावपि किमन्येन वरेणात्र एतावद्धीवृतम् मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगेत् विलोकिताभ्याम् गदितो भगवान् कमले कमलेक्षणा आवां जहीनयत्रुर्वि सलीलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्कृतास्वयं प्रभावमस्यादेव्यास्तु भूयः शृणु ते ऐं ॐ इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवीमहात्मे मधुपैटववधो नाम प्रथमोऽध्यायः जालेली सेवा श्री दुर्गामाते शिचरणी सविनय समर्पण करीत आहे मी रवींद्र चौधरी आपण सर्वांना नम्र विनंती करतो की माझ्या या व्हिडिओ चॅनलला आपण लाईक करा शेअर करा सबस्क्राईब करा